श्रीमद् वाल्मीकि रामायणम् अयोध्याकाण्डम् एक अधिकशततमः सर्गः। तं तु रामः समाज्ञाय भ्रातरं गुरुवत्सलं लक्ष्मणेन सह भ्रात्रा प्रष्टुं समुपचक्रमे। किमेतदिच्छेयम् अहं श्रोतुं प्रव्याहृतं त्वया, यस्मात् त्वम् आगतः देशम् इमं चीरजटाजिने। यन्निमित्तम् इमं देशं कृष्ण अजिनजटाधरः हित्वा राज्यं प्रविष्टः त्वं तत्सर्वं वक्तुमर्हसि। इत्युक्तः कैकेयीसुतः काकुस्तेन महात्मना प्रगृह्य बलवद्भूयः प्राञ्जलिर्वाक्यमब्रवीत्। आर्य तातः परित्यज्य कृत्वा कर्मसु दुष्करं गतः स्वर्गं महाबाहुः पुत्रशोकाभिपीडितः। स्त्रिया नियुक्तः कैकेय्या मम मात्रा परन्तप चकार स महत्पापम् इदम् आत्मयशोहरं। सा राज्यफलम् अप्राप्य विधवा शोककर्षिता पतिष्यति महाघोरे नरके जननी मम। तस्य मेधासभूतस्य प्रसादं कर्तुमर्हसि। अभिषिञ्चस्व च अद्य एव राज्येन मघवानिव। इमाः प्रकृतयः सर्वाः विधवा मातरश्चयाः तत्सकाशम् अनुप्राप्ताः प्रसादं कर्तुमर्हसि। तथा अनुपूर्व्य युक्तश्च युक्तं च आत्मनि मानदः राज्यं प्राप्नुहि धर्मेण स कामान् सुहृदः कुरु। भवतु अविधवा भूमिः समग्रापतिना त्वया शशिना विमलेन इव शारदी रजनी यथा। येभिश्च सचिवैः सार्धं शिरसा याचितः मया भ्रातुः शिष्यस्य दासस्य प्रसादं कर्तुमर्हसि। तदिदं शाश्वतं पितृयं सर्वं सचिवमण्डलं पूजितं पुरुषव्याघ्र न अतिक्रमितुम् अर्हसि। एवमुक्त्वा महाबाहुः स बाष्पः कैकेयीसुतः रामस्य शिरसा पादौ जग्राह भरतः पुनः। तं मत्थम् इव मातङ्गं निःश्वसन्तं पुनः पुनः भ्रातरं भरतं रामः परिसृज्य इदमब्रवीत्। कुलीनः सत्त्वसम्पन्नः तेजस्वी चरितव्रतः राजहेतोः कथं पापम् आचरेत् मद्विदो जनः। न दोषं त्वयि पश्यामि सूक्ष्ममपि अरिसूदन न चापि जननी बाल्यात् त्वं विगर्हितुम् अर्हसि। कामकारः महाप्राज्ञ गुरूणां सर्वदा अनघ उपपन्नेषु दारेषु पुत्रेषु च विधीयते। वयम् अस्य यथा लोके सङ्ख्याताः सौम्य साधुभिः भार्याः पुत्राश्च शिष्याश्च त्वमपि ज्ञातुमर्हसि। वने वाचीरवसनं सौम्य कृष्णाजिन अम्बरम् राज्ये वापि महाराजः मां वासयितुम् ईश्वरः। यावत् पितरि धर्मज्ञ गौरवं लोकसत्कृते तावत् धर्मकृतां श्रेष्ठ जनन्याम् अपि गौरवम्। एताभ्यां धर्मशीलाभ्यां वनं गच्छ इति राघव। मातापितृभ्यां मुक्तो अहं कथम् अन्यत् समाचरे। त्वया राज्यम् अयोध्यायां प्राप्तव्यं लोकसत्कृतं वस्तव्यं दण्डकारण्ये मया वल्कलवाससा। एवमुक्त्वा महाराजः विभागं लोकसन्निधौ व्यादिश्य च महाराजः दिवं दशरथः गतः। स च प्रमाणं धर्मात्मा राजा लोकगुरुः तव पित्रा दत्तं यथा भागम् उपभोक्तुं त्वम् अर्हसि। 14 समाः सौम्य दण्डकारण्यमाश्रितः उपभोक्ष्येतु अहं दत्तं भागं पित्रा महात्मना। यदब्रवीत् मां नरलोकसत्कृतः पिता महात्मा विबुधाधिप उपमः तदेव मन्ये परमात्मनः हितं न सर्वलोकेश्वर भावम् अव्ययम्। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे एक अधिकशततमः सर्गः। श्री सीतारामाभ्यां नमः। 2 सर्गः। रामस्य वचनं श्रुत्वा भरतः प्रत्युवाचः किं मे धर्माद् विहीनस्य राजधर्मः करिष्यति। शाश्वतो अयं सदा धर्मः स्थितः अस्मासु नरषभ। ज्येष्ठे पुत्रे स्थिते राजा न कनीयान् भवेत् नृपः। स समृद्धां मया सार्धम् अयोध्यां गच्छ राघव। अभिषेचय च आत्मानं कुलस्य अस्य भवायनः। राजानं मानुषं प्राहुः देवत्वे सम्मतः मम। यस्य धर्मार्थसहितं वृत्तम् आहुः अमानुषं। केकयस्ते च मयि तु त्वयि च अरण्यमाश्रिते। धीमान् स्वर्गं गतः राजा यायजूकः सदां मतः। निष्क्रान्तमात्रे भवति सह सीते स लक्ष्मणे
दुःखशोक अभिभूतस्तु राजा त्रिदिवम् अभ्यगात् उत्तिष्ठ पुरुषव्याघ्र कियताम् उदकं पितुः अहं च अयं च शत्रुघ्नः पूर्वमेव कृत उदकौ प्रियेण किल दत्तं हि पितृलोकेषु राघव अक्षयं भवतीति आहुः भवांश्चैव पितुः प्रियः त्वामेव शोचन् तव दर्शनईप्सुः त्वय्येव सक्ताम् अनिवर्त्य बुद्धिं त्वया विहीनः तव शोकरुग्णः त्वां संस्मरण्येव गतः पिता ते इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 82तमः सर्गः 2+शततमः सर्गः सीतारामाभ्यां नमः 3+शततमः सर्गः तां श्रुत्वा करुणां वाचं पितुः मरणसंहितां राघवः भरतेन उक्तां बभूव गतचेतनः तं तो वज्रमिव उत्सृष्टम् आहवे दानव अरिणा वाग्वज्रं भरतेन उक्तम् अमनोज्ञं परन्तपः प्रगृह्य रामः बाहू वै पुष्पितांग इव द्रुमः वने परशुना कृत्तः तथा भुवि पपातः तथा हि पतितं रामं जगत्यां जगदीपतिं कूलगाधपरिश्रान्तं प्रसुप्तं इव कुञ्जरं भ्रातरः ते महेश्वासं सर्वतः शोककर्षितं रुदन्तः सह वैदेह्या शिशिशुः सलिलेन वै स तं सज्ञां सुनर्लब्ध्वा नेत्राभ्याम् अश्रुम् उत्सृजन् उपाक्रामत काकुत्स्थः कृपणं बहुभाषितुं स रामः स्वर्गतं श्रुत्वा पितरं पृथिवीपतिम् उवाच भरतं वाक्यं धर्मात्मा धर्मसंहितं किं करिष्यामि अयोध्यायां ताते दिष्टां गतिं गते कस्तां राजवरात् हीनाम् अयोध्यां पालयिष्यति किं नो तस्य मया कार्यं दुर्जातेन महात्मनः यो मृतः मम शोकेन स मया न च संस्कृतः अहो भरत सिद्धार्थः येन राजा त्वया अनघ शत्रुघ्नेन च सर्वेषु प्रेतकृत्येषु सत्कृतः निष्प्रदानाम् अनेकाग्रां नरेन्द्रेण विना कृताः निवृत्तवनवासो अपि न अयोध्यां गन्तुमुत्सहे समाप्तवनवासं माम् अयोध्यायां परन्तप को अनुशासिष्यति पुनः ताते लोकान्तरं गते पुरा प्रेक्ष्य सुवृत्तं मां पिता यानि आह सान्त्वयन् वाक्यानि तानि शोष्यामि कुतः कर्णसुखानि अहम् एवमुक्त्वा भरतं भार्यामभ्येत्य राघवः उवाच शोकसन्तप्तः पूर्णचन्द्रनिभानना सीते मृतस्ते श्वशुरः पितृहीनो असि लक्ष्मण भरतः दुःखमाचष्टे स्वर्गतिं पृथिवीपतेः ततो बहुगुणं तेषां बाष्पं नेत्रेषु अजायत तथा ब्रुवति काकुस्ते कुमाराणां यशस्विनां ततस्ते भ्रातरः सर्वे भृशम् आश्वास्य दुःखितम् अब्रुवन् जगदीभर्तुः क्रियताम् उदकं पितुः सा सीता स्वर्गतं श्रुत्वा श्वशुरं तं महानृपं नेत्राभ्यामश्नुपूर्णाभ्यां न शशाक ईक्षितुं प्रियं सान्त्वयित्वा तु रतां रामः रुदतीं जनकात्मजाम् उवाच लक्ष्मणं तत्र दुःखितं वचः आनय इङ्गुदिपिण्याकं क्षीरमाहर च उत्तरं जलक्रियार्थं तातस्य गमिष्यामि महात्मनः सीतापुरस्ताद् व्रजतो त्वं येनाम् अभितः व्रज अहं पश्चात् गमिष्यामि गतिः एषा सुदारुणा ततो अनुगः तेषां विदितात्मा महामतिः मृदुः दान्तश्च कान्तश्च रामे च दृढभक्तिमान् सुमन्त्रैः तैः नृपसुतैः सार्धमाश्वासे राघवम् अवतारयद् आलम्ब्य नदीं मन्दाकिनीं शिवां ते सुतीतां ततः कृष्णात् उपगम्य यशस्विनः नदीं मन्दाकिनीं रम्यां सदा पुष्पितकाननां शीघ्रस्रोतसम् आसाद्य तीर्थं शिवम् अकर्दमं शिशिचुः तद् उदकं राज्ञे तद् एतद् भवतु इति प्रगृह्यतो महीपालः जलापूरितमञ्जलिं दिशं याम् अभिमुखः रुदन् वचनमब्रवीत् एतत्ते राजशार्दूल विमलं तोयम् अक्षयं पितृलोकगतस्य अद्य मद्दत्तम् उपतिष्ठतु ततो मन्दाकिनीतीरं प्रत्युत्तीर्य स राघवः पितुश्चकार तेजस्वी निर्वापं भ्रातृभिः सह ऐङ्गुदं बदरैः मिश्रं
पिण्याकं दर्भसंस्थरे न्यस्य रामः सुदुःखार्थः रुदन् वचनमब्रवीत् इदं वंश्व महाराज प्रीतः यदाशना भयं यद् अन्नः पुरुषः भवति तदन्नाः तस्य देवताः ततः तेन एव मार्गेण प्रत्युत्तीर्य सरित्तटात् आरुरोहणनरव्याघ्रः रम्यसानुं महीधरं ततः पर्णकुटीद्वारमासाद्य जगतीपतिः परिजग्राह पाणिभ्याम् उभौ भरतलक्ष्मणौ तेषां तु रुदतां शब्दान् प्रतिशब्दः अभवत् गिरौ भ्रातॄणां सह वैदेह्या सिंहानां नर्दताम् इव महाबलानां रुदतां कुर्वताम् उत कम्पितुः विज्ञाय तुमुलं शब्दं त्रस्ता भरतसैनिकाः अब्रुवं शापि रामेण भरतः सङ्गतः ध्रुवं तेषामेव महान् शब्दः शोचतां पितरं वृथम् अत वाहान् परित्यज्य तं सर्वे अभिमुखाः स्वनम् अपि एकमनसः जग्मुः यथास्थानं प्रधाविताः हयैः अन्ये गजैः अन्ये रथैरन्ये सुअलङ्कृतैः सुकुमाराः तथैव अन्ये पद्भिः एव नराययुः अचिरप्रोषितं रामं चिरविप्रोषितं यथा द्रष्टुकामः जनः सर्वे जगाम सहसा आश्रमं भ्रातॄणां त्वरिताः ते तु द्रष्टुकामाः समागमं यैः बहुविधैः यानैः नेमि समाकुलैः सा भूमिः बहुभिः यानैः रथनेमि समाहता मुमोच तुमुलं शब्दं द्यौः इव अभ्रसमागमे तेन वित्रासिता नागाः करेणो परिवारिताः आवासयन्तः गन्धेन जग्मुः अन्यद्वनं ततः वराहवृकसिंहाश्च महिषा स्मृमराः तथा व्याघ्रगोकर्णगवया वित्रेसुः पृषतैः सह रताह्वहंसा नत्यूहाः प्लवाः कारण्डवाः परे तथा पुंस्कोकिलाः क्रौञ्चा विसज्ञा बेजिरे दिशः तेन शब्देन वित्रस्तैः आकाशं पक्षिभिः वृथं मनुष्यैः आवृता भूमिः उभयं प्रबभौ तदा ततस्तं पुरुषव्याघ्रं यशस्विनम् अकल्मषम् आसीनं स्थण्डिले रामं ददर्श सहसा जनः विगर्ह्यमाणः कैकेयीं मन्तरासहितामपि अभिगम्य जनो रामं बाष्पपूर्णमुखो अभवत् तान् नरान् बाष्पपूर्णाक्षान् समीक्ष्य सुदुःखितान् परिष्वजत धर्मज्ञः पितृवान् मातृवत् च सः स तत्र कांक्षेत् परिशस्वजेदरान् नराश्च केचित् तम् अभ्यवादयन् चकार सर्वान् स वयस्य बान्धवान् यथार्हमासाद्य तदा नृपात्मजः ततः तेषां रुदतां महात्मनां भुवं च कं च अनुविनादयन् स्वनः गुहागिरीणां च दिशश्च सन्ततं मृदङ्गघोषप्रतिमः विशुश्रुवे इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 3+अधिकशततमः सर्गः। सीतारामाभ्यां नमः। 4+शततमः सर्गः। वसिष्ठः पुरतः कृत्वा दारान् दशरथस्य च अभिचक्राम तं देशं रामदशरथर्षितः राजपत्न्यश्च गच्छन्त्यः मन्दं मन्दाकिनीं प्रति ददृशुस्तत्र तत्तीर्थं रामलक्ष्मणसेवितं कौसल्या बाष्पपूर्णेन मुखेन परिशुष्यता सुमित्रामब्रवीद्दीनां याश्च अन्यान् राजयोषितः इदं तेषामनाथानां क्लिष्टम् अक्लिष्टकर्मणां वने प्राक्खलनं तीर्थं ये ते निर्विषयीकृताः इतः सुमित्रे पुत्रस्ते सदा जलम् अतन्द्रितः स्वयं हरति सौमित्रिः मम पुत्रस्य कारणात् जगन्यम् अपि ते पुत्रः कृतवान् न तु गर्हितः भ्रातुः यदर्थरहितं सर्वं तद् गर्हितं गुणैः अद्यायम् अपि ते पुत्रः अद्य अयमपि ते पुत्रः क्लेशानाम् तथा उचितः नीच अनर्थसमाचारं सज्जं कर्म प्रमुञ्चतु दक्षिणाग्रेषु दर्भेषु सा ददर्श महीतले पितुरिङ्गिदिपिण्याकं
न्यस्तम् आयतलोचना तं भूमौ पितुरार्थेन न्यस्तं रामेण वीक्षसा उवाच देवी कौसल्या सर्वाः दशरथस्त्रियः इदम् इक्ष्वाकुना तस्य राघवस्य महात्मनः राघवेण पितुर्दत्तं पश्यत एतत् यथाविधि तस्य देवसमानस्य पार्थिवस्य महात्मनः न एतद् औपैकं मन्ये भुक्तभोगस्य भोजनं चतुरन्तां महीं भुक्त्वा महेन्द्रसदृशो भुवि कथम् इंगुदि पिण्याकं स भुङ्क्ते वसुधाधिपः अथ दुःखतरं लोके न किञ्चित् प्रतिभाति मे यत्र रामः पितुः दद्यात् इंगुदी च ओदं वृद्धिमान् रामेण इंगुदिपिण्याकं पितुर्दत्तं समीक्ष मे कथं दुःखेन हृदयं न स्फोटति सहस्रदा श्रुतिस्तु खलु इयं सत्या लौकिकी प्रतिभाति मे यद् अन्नः पुरुषः भवति तद् अन्नः तस्य देवताः एवमार्तां स पत्न्यस्ताः जग्मुः आश्वास्यतां तदा ददृशुः च आश्रमे रामं स्वर्गच्युतम् इव अमरम् तं भोगैः सम्परित्यक्तं रामं सम्प्रेक्ष्य मातरः आर्ताः मुमुचुः अश्रूणि सस्वरं शोककर्षिताः तासां रामः समुत्थाय जग्राह चरण अम्बुजान् मातॄणाम् अनुजव्याग्रह सर्वासां सत्यसङ्ग्रह ताः पाणिभिः सुखस्पर्शैः मृदु अङ्गुलितलैः शुभैः प्रममार्जु रजः पृष्ठात् रामस्य आयतलोचनाः सौमित्रिः अपि ताः सर्वा मातृः सम्प्रेक्ष्य दुःखितः अभ्यवादयत् आसक्तं शनैः रामात् अनन्तरं यथा रामे तथा तस्मिन् सर्वा ववृतिरे स्त्रियः वृत्तिं दशरथात् जाते लक्ष्मणे शुभलक्षणे सीतापि चरणांस्तासाम् उपसंगृह्य दुःखिता शुश्रूषणम् अश्रुपूर्णाक्षी सम्बभूव अग्रतस्थिता तां परिष्वज्य दुःखार्ता माता दुहितरं यथा वनवासकृतां दीनां कौसल्या वाक्यमब्रवीत् वैदेहराजन्यसुधा स्नुषा दशरथस्य च रामपत्नी कथं दुःखं सम्प्राप्ता विजने वने पद्मम् आतपसन्तप्तं परिक्लिष्टम् इव उत्फलं काञ्चनं रजसादस्तं क्लिष्टं चन्द्रमिव अम्बुदैः मुखं ते प्रेक्ष्य मां शोकः दह्यति अग्निरिवाश्रयं भृशं मनसि वैदेही व्यसन अरणिसम्भवः ब्रुवन्त्या एवं अर्थायां जनन्यां भरत अग्रजः पादौ आसादे जग्राह वसिष्ठस्य च राघवः पुरोहितस्य अग्निसमस्य तस्य वै बृहस्पतेः इन्द्र इव अमराधिपः प्रगृह्य पादौ सुसमृद्धतेजसः सहैव तेन उपविवेश राघवः ततो जगन्यं सहितैः स्वमन्त्रिभिः पुरप्रधानैश्च तथैव सैनिकैः जनेन धर्मज्ञतमेन धर्मवान् उपोपविष्टः भरतः तदा अग्रजम् उपोपविष्टस्तु तदा अतिवीर्यवान् तपस्विवेशेन समीक्ष्य राघवं श्रिया ज्वलन्तं भरतकृत अञ्जलिः यथा महेन्द्रः प्रयतः प्रजापतिं किम् एष वाक्यं भरतो अद्य राघवं प्रणम्य सत्कृत्य च साधु वक्ष्यति इतीव तस्य आर्यजनस्य तत्त्वतः बभूव कौतूहलम् उत्तमं तदा स राघवः सत्यधृतिश्च लक्ष्मणः महानुभावः भरतश्च धार्मिकः वृताः सुहृद्भिश्च विरेजिरे अध्वरे यथा सदस्यैः सहिताः त्रयो अग्नयः इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे चतुरधिकशततमः सर्गः सीतारामाभ्यां नमः।
पञ्चाधिकशततमः सर्गः। ततः पुरुषसिंहानां वृथानां तैः सुहृद्गणैः शोचतामेव रजनी दुःखेन व्यत्यवर्तत। रजन्यां सुप्रभातायां भ्रातरः ते सुहृद्वृताः मन्दाकिन्यां कुतं जप्यं कृत्वा रामम् उपागमन्। तूष्णीं ते समुपासीनाः न कश्चित् किञ्चिदब्रवीत्। भरतस्तु सुहृद्मध्ये रामं वचनमब्रवीत्। सान्त्विता मामिका माता दत्तं राज्यमिदं मम तद्ददामि तवैव अहं भुङ्क्ष्व राज्यम् अकण्टकं। महता एव अम्बुवेगेन भिन्नः सेतुर्जलागमे दुरावरं त्वदन्येन राज्यखण्डम् इदं महत्। गतिं खरैव अश्वस्य तक्षस्येव पतत्रिणः अनुगन्तुं न शक्तिर्मे गतिं तव महीपते। सुजीवं नित्यशः तस्य यः परैः उपजीव्यते राम तेन तु दुर्जीव्यं यः परान् उपजीवति। यथा तु रोपितः वृक्षः पुरुषेण विवर्धितः ह्रस्वकेन दुरारोहः रूढस्कन्दः महाद्रुमः स यदा पुष्पितः भूत्वा फलानि न विदर्शयेत् सतां न अनुभवेत् प्रीतिं यस्य हेतु प्ररोपितः। एष उपमा महाबाहो तदर्थं वेतुमर्हसि। यत्र त्वम् अस्मान् वृषभः भर्ता भृत्यान्न शादिः। श्रेण्यस्त्वा महाराज पश्यन्तु अग्रयाश्च सर्वशः प्रतपन्तमिव आदित्यं राज्यस्थितम् अरिन्दमम्। तथा अनुयाने काकुस्थमत्ताः नर्दन्तु कुञ्जराः अन्तःपुरगता नार्यः नर्दन्तु सुसमाहिताः। तस्य साधु अनुमन्यन्थ नागराः विविधा जनाः। भरतस्य वचः श्रुत्वा रामं प्रति अनुयाचतः। तमेवं दुःखितं प्रेक्ष्य विलपन्तं यशस्विनं रामः कृतात्मा भरतं सम् आश्वासयत् आत्मवान्। न आत्मनः कामकारो हि पुरुषः अयम् अनीश्वरः। इतरतश्च येनं कृतान्तः परिकर्षति। सर्वे क्षयान्ताः निचयाः पतनान्ताः समुच्छयाः संयोगाः विप्रयोगान्ताः मरणान्तं च जीवितं। यथा फलानां पक्वानां न अन्यत्र पतनात् भयम् एवं नरस्य जातस्य न अन्यत्र मरणात् भयम्। यथा आगारं दृढस्थूणां जीर्णं भूत्वा उपसीदति तथा अवसीदन्ति नराः जरा मृत्यो वशङ्गताः। अत्येति रजनी यातु सा न प्रतिनिवर्तते याति एव यमुना पूर्णं समुद्रम् उदकार्णवम्। अहोरात्राणि गच्छन्ति सर्वेषां प्राणिनामिह आयुं शीर्षपयन्ति आशु ग्रीष्मे जलमिव अंशवः। आत्मानम् अनुशोचत्वं किम् अन्यम् अनुशोचसि। आयुः तु हीयते यस्य स्थितस्य अस्य गतस्य च सः एव मृत्युर्व्रजति सः मृत्युः निषीदति। गत्वा सुदीर्घमध्वानं सः मृत्युः निवर्तते। गात्रेषु वलयः प्राप्ताः श्वेताश्चैव शिरोरुहाः। जरया पुरुषः जीर्णः किं हि कृत्वा प्रभावयेत्। नन्दन्ति उदित आदित्ये नन्दन्ति अस्तमिते अहनि। आत्मनः न अवबुध्यन्ते मनुष्याः जीवितक्षयं। हृष्यत् ऋतुमुखं दृष्ट्वा नवमिवागतं ऋतूनां परिवर्तेन प्राणिनां प्राणसंक्षयः। यथा काष्ठं च समेयातां महार्णवे समेते तु व्यपेयातां कालमासाद्य कञ्चन। एवं भार्याश्च पुत्राश्च ज्ञातयश्च वसूनि च समेते व्यवधावन्ति ध्रुवः हि येषां विना भवः। न अत्र कश्चिद् यथा भावं प्राणी समधिवर्तते तेन तस्मिन् सामर्थ्यं प्रेतस्य अस्ति अनुशोचतः। यथा हि सार्थं गच्छन्तं ब्रूयात् कश्चित् पथि स्थितः अहम् अपि आगमिष्यामि पृष्ठतः भवतामिति। एवं पूर्वैः गतः मार्गे पितृपैतामहैः ध्रुवः तम् आपन्नः कथं शोचेत यस्य नास्ति व्यतिक्रमः। वयसः पदमानस्य स्रोतसः वा अनिवर्तिनः आत्मा सुखे नियोक्तव्यः सुखभाजः प्रजाः स्मृताः। धर्मात्मा सुशुभैः कृष्णैः क्रतुभिश्च आप्तदक्षिणैः दूतपापः गतः स्वर्गं पितानः पृथ्वीपतिः भृत्यानां वर्णात् सम्यक् प्रजानां परिपालनात्
अर्थ आदानाच्च धर्मेण पिता नः त्रिदिवं गतः कर्मभिस्तु शुभैः इष्टैः कृतभिश्च आप्तदक्षिणैः स्वर्गं दशतः प्राप्तः पिता नः पृथिवीपतिः इष्ट्वा बहुविधैः यज्ञभागांश्च अवाप्य पुष्कलान् उत्तमं च आयुः आसाद्य स्वर्गतः पृथिवीपतिः आयुः उत्तममासाद्य भोगानपि च राघवः न स शोचः पिता ताता स्वर्गतः सत्कृतः सतां स जीर्णमानुषं देहं परित्यज्य पिताहीनः देवीं रुद्धिम् अनुप्राप्तः ब्रह्मलोकविहारिणीं तं तु न एवं विधः कश्चित् प्राज्ञः शोचितुमर्हसि त्वद्विदः मद्विदश्चापि श्रुतवान् बुद्धिमत्तरः एते बहुविधाः शोकाः विलापरुदिते तदा वर्जनीया हि धीरेण सर्व अवस्थासु धीमता स स्वस्थः भव मा शोकः यात्वा च आवस तां पुरीं तथा पित्रा नियुक्तो असि वशिना वदतां वर यत्र अहमपि तेनैव नियुक्तः पुण्यकर्मणा तत्रैव अहं करिष्यामि पितुः आर्यस्य शासनं न मया शासनं तस्य त्यक्तुं न्यायं मरिन्दमः स त्वयापि सदा मान्यः स वै बन्धुः स नः पिता तद्वचः पितुः एव अहं सम्मतं धर्मचारिणां कर्मणा पालयिष्यामि वनवासेन राघव धार्मिकेन अनृशंसेन नरेण गुरुवर्तिना भवितव्यं नरव्याघ्र परलोकं जिगीषता आत्मानम् अनुतिष्ठत्वं स्वभावेन नरषभ निशाम्यतु शुभं वृत्तं पितुर्दशरथस्य नः इत्येवमुक्त्वा वचनं महात्मा पितुः निदेशात् प्रतिपालनार्थं यवीयसम्भ्रातरम् अर्थवच्च प्रभुः मुहूर्तात् विराम रामः इत्याशि श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 5 सर्गः सीतारामाभ्यां नमः। 6 सर्गः एवमुक्त्वा तु विरते रामे वचनमर्थवत् ततो मन्दाकिनी तीरे रामं प्रकृतिवत्सलम् उवाच भरतश्रितं धार्मिकं वचः को हि स्यादीदृशः लोके यादृशः त्वम् अरिन्दम न त्वां प्रव्यतयेत् दुःखं प्रीतिः वा न प्रकर्षयेत् सम्मतश्चापि वृद्धानां तांश्च पृच्छसि संशयान् यथा मृतः तथा जीवन् यथा असति तथा सति यस्य एष बुद्धिलाभः स्यात् परितप्येत केन सह पर अवरज्ञः यश्च स्यात् यथा त्वं मनुजाधिपः स एव व्यसनं प्राप्य न विषीदितुम् अर्हति अमरोपम सत्त्वः त्वं महात्मा सत्यसङ्गरः सर्वज्ञः सर्वदर्शी च बुद्धिमाश्च असि राघव न त्वाम् एवं गुणैः युक्तं प्रभव अभव कोविधम् अविषह्यतमं दुःखम् आसादयितुमर्हति प्रउषिते मयि यत्पापं मात्रा मत्कारणात् कृतं क्षुद्रया तद् अनिष्टं मे प्रसीदतु भवान् मम धर्मबन्धेन बद्धो अस्मि तेन इमां न इह मातरं हन्मि तीव्रेण दण्डेन दण्डार्हां पापकारिणीं कथं दशरथाज्जातः शुभ अभिजनकर्मणः जानन् धर्मम् अधर्मं च कुर्यां कर्म जुगुप्सितं गुरुः क्रियावान् वृद्धश्च राजा प्रेतः पिता इति च तातं न परिगर्हे अहं दैवतं च इति संसदि को हि धर्मार्थयोः हीनम् ईदृशं कर्म किल्बिषं स्त्रियः प्रियचिकीर्षुः सन् कुर्यात् धर्मज्ञ धर्मवित् अन्तःकाले हि भूतानि मुह्यन्ति इति पुरा श्रुतिः राज्ञा एवं कुर्वता लोके प्रत्यक्षा सा श्रुतिः कृता साधु अर्थम् अभिसन्धाय क्रोधान् मोहाच्च साहसात् तातस्य यद् अतिक्रान्तं प्रत्याहरतु तद्भवान् पितुर्हि समतिक्रान्तं पुत्रः यः साधु मन्यते तद् अपत्यं मतं लोके विपरीतम् अतो अन्यथा तद् अपत्यं भवान् अस्तु मा भवान् दुष्कृतं पितुः
अति यत्तत्कृतं कर्म लोके धीरविगर्हितं कैकेयी मां च तातं च सुहृदो बान्धवांश्च नः पौरजानपदान् सर्वान् स्त्रातुं सर्वमिदं भवान् क्व च अरण्यं क्व च क्षात्रं क्व जटाः क्व च पालनम् ईदृशं व्याहतं कर्म न भवान् कर्तुमर्हति एष हि प्रथमो धर्मः क्षत्रियस्य अभिषेचनं येन शक्यं महाप्राज्ञा प्रजानां परिपालनं कश्च प्रत्यक्षम् उत्सृज्य संशयस्थम् अलक्षणम् आयतिस्थं चरेद् धर्मं क्षत्रबन्धुः अनिश्चितम् अतः क्लेशजम् एव त्वं धर्मं चरितुम् इच्छसि धर्मेण चतुरः वर्णान् पालयन् क्लेशमाप्नुहि चतुर्णामाश्रमाणां हि गार्हस्थ्यं श्रेष्ठम् उत्तमम् आहुः धर्मज्ञाः तं कथं त्यक्तुमिच्छसि श्रुतेन बालः स्थानेन जन्मना भवतः हि अहं स कथं पालयिष्यामि भूमिं भवति तिष्ठति हीनबुद्धिगुणः बालः हीनस्थानेन चापि अहं भवता च विना अभूतः न वर्तयितुम् उत्सहे इदं निखिलम् अपि अग्रयं राज्यं पित्रयम् अकण्टकम् अनुषादी स्वधर्मेण धर्मज्ञ सखबान्धवैः इह एव त्वामभिषिञ्चन्तो सर्वाः प्रकृतयः सह ऋत्विजः स वसिष्ठाश्च मन्त्रवित् मन्त्रकोविदाः अभिषिक्तः त्वम् अस्माभिः अयोध्यां पालने व्रज विजित्य तरसा लोकान् मरुद्भिः इव वासवः ऋणानि त्रीणि अपाकुर्वन् दुर्हृदः साधु निर्दहन् सुहृदः तर्पयन् कामैः त्वमेव अत्र अनुषादि माम् अद्य आर्य मुदिताः सन्तु सुहृदः ते अभिषेचने अद्य भीताः पलायन्तो दुष्प्रदास्ते दिशो दश आक्रोशं मम मातुश्च प्रमृज्य पुरुषर्षभ अद्य तत्र भवन्तं च पितरं रक्ष किल्बिषात् शिरसा त्वाम् अभियाचे अहं कुरुष्व करुणां मयि बान्धवेषु च सर्वेषु भूतेषु इव महेश्वरः अथवा पृष्ठतः कृत्वा वनमेव भवान् इतः गमिष्यामि भवता सार्धम् अपि अहं तथा अभिरामः भरतेन तां यथा प्रसाद्यमानः शिरसा महीपतिः न चैव चक्रे गमनाय सत्त्ववान् मतिं पितुः तद्वचने प्रतिष्ठितः तदद्भुतं स्थैर्यमवेक्ष्य राघवे समं जनः हर्षमवाप दुःखितः न याति अयोध्याम् इति दुःखितो अभवत् स्थिरप्रतिज्ञत्वम् अवेक्ष्य हर्षितः तं ऋत्विजः नैगमयूतवल्लभाः तथा विसज्ञा अश्रुकलाश्च मातरः तथा ब्रुवाणं भरतं प्रतुष्टुभुः प्रणम्य रामं च ययाचिरे सः इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे षडधिकशततमः सर्गः सीतारामाभ्यां नमः। सप्ताधिकशततमः सर्गः पुनरेवं ब्रुवाणं तं भरतं लक्ष्मण अग्रजः प्रत्युवाच ततः श्रीमान् ज्ञातिमध्ये सुसत्कृतः उपपन्नं इदं वाक्यं यः त्वमेव अभाषताः जातः पुत्रः दशरथात् कैकेय्यां राजसत्तमात् पुरा भ्रातः पितानहः स मातरं ते सम् उद्वहन् मातामहे सम् अश्रौषीत राज्यशुल्कम् अनुत्तमं देवासुरे च संग्रामे जनन्यै तव पार्थिवः सम्प्रहृष्टः ददौ राजा वरम् आराधितः प्रभो ततः सा प्रतिश्राव्य तव माता यशस्विनी अयाचत नरश्रेष्ठं द्वौ वरवर्णिनी तव राज्यं नरव्याघ्र मम प्रव्राजनं तथा तच्च राजा तथा तस्यै नियुक्तः प्रददौ वरं तेन पित्रा अहमपि अत्र नियुक्तः पुरुषर्षभ 14 वने वासं वर्षाणि वरदानिकं सोऽयं वनम् इदं प्राप्तः निर्जनं लक्ष्मण अन्वितः सीतया च अप्रतिद्वन्द्वः सत्यवादे स्थितः पितुः भवानपि तथा इत्येव पितरं सत्यवादिनं कर्तुम् अर्हसि राजेन्द्र क्षिप्रमेव अभिषिञ्चनात् ऋणात् मोचय राजानं मत्कृते भरत प्रभुं पितरं त्राहि धर्मज्ञ मातरं च अभिनन्दय श्रूयते धीमता तात श्रुतिः गीता यशस्विना गायेन यजमानेन गयेषु एव पितॄन् प्रति
पुत् नामः नरकात् यस्मात् पितरं त्रायते सुतः तस्मात् पुत्र इति प्रोक्तः पितॄन्यः पाति सर्वतः ऐष्ठव्या बहवः पुत्राः गुणवन्तः बहुश्रुताः तेषां वै समवेतानाम् अपि कश्चित् गयां व्रजेत् एवं राजर्षयः सर्वे प्रतीता रघुनन्दन तस्मात् राहि नरश्रेष्ठ पितरं नरकात् प्रभो अयोध्यां गच्छ भरत प्रकृतेः उपरञ्जय शत्रुघ्नसहितः वीर सह सर्वैः द्विजादिभिः प्रवेक्ष्ये दण्डकारण्यम् अहमपि अविलम्बयन् आभ्यां तो सहितः वीर वैदेह्य लक्ष्मणेन च त्वं राजा भरत भव स्वयं नराणां वन्यानाम् अहमपि राजराट् मृगाणां गच्छ त्वं पुरवरम् अद्य संप्रहृष्टः संहृष्टस्तु अहमपि दण्डकान् प्रवेक्ष्ये छायां ते दिनकरभाः प्रबाधमानं वर्षत्रं भरत करोतु मूर्ध्नि शीताम् एतेषामहमपि काननद्रुमाणां छायां तामतिशयिनीं शनैः शयिष्ये शत्रुघ्नस्तु अतुलमतिः तु ते सहायः सौमित्रिः मम विदितः प्रधानमित्रं चत्वारः तनयवराः वयं नरेन्द्रं सत्यस्तं भरतचराम विषीद इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 7+100तमः सर्गः सीतारामाभ्यां नमः 8+100तमः सर्गः आश्वासयन्तं वरदं जाबालिः ब्राह्मणोत्तमः उवाच रामं धर्मज्ञं धर्म अपेतम् इदं वचः साधु राघव मा भूते बुद्धिः एवं निरर्तिका प्राकृतस्य नरस्य इव हि आर्यबुद्धेः तपस्विनः कः कस्य पुरुषः बन्धुः किम् आप्यं कस्य केनचित् एको हि जायते जन्तुः एक एव विनश्यति तस्मात् माता पिता च इति राम सज्जेत यो नरः उन्मत्त इव स ज्ञेयः नास्ति कश्चिद् हि कस्यचित् यथा ग्रामान्तरं गच्छन् नरः कश्चिद् बहिः वसेत् उत्सृज्य तम् आवासं प्रतिष्ठेत अपरे अहनि एवमेव मनुष्याणां पिता माता गृहं वसु आवासमात्रं काकुस्थ सज्जन्ते न अत्र सज्जनाः पित्रयं राज्यं समुत्सृज्य स न अर्हसि नरोत्तम आस्तातुं कापतं दुःखं विषमं बहुकण्टकं समृद्धायाम् अयोध्यायाम् आत्मानम् अभिषेचय एकवेणीधरा हि त्वां नगरी सम्प्रतीक्षते राजभोगान् अनुभवन् महार्हान् पार्थिवात्मज विहर त्वम् अयोध्यायां यथा शक्रः त्रिविष्टपे न ते कश्चित् दशरथः त्वं च तस्य च कश्चन अन्यो राजा त्वम् अन्यः तु तस्मात् कुरु यदुच्यते बीजमात्रं पिता जन्तोः शुक्रं शोणितमेव च संयुक्तं ऋतुमात्रा पुरुषस्य इह जन्म तत् गतः स नृपतिः तत्र गन्तव्यं यत्र तेन वै प्रवृत्तिः एषा भूतानां त्वं तु मिथ्या विहन्यसे अर्थधर्मपरा ये तान् शोच्छामि न इतरान् ते हि दुःखम् इह प्राप्य विनाशं प्रेत्य लेभिरे अष्टका देवत्यम् इति अयं प्रसृतो जनः अन्नस्य उपद्रवं पश्य मृतो हि किम् अशिष्यति यदि मुक्तम् इह अन्येन देहम् अन्यस्य गच्छति दद्यात् प्रवसतां श्राद्धं न तत् पत्यशनं भवेत् दानसंवनना हि एते ग्रन्थाः मेधाविभिः कृताः यजस्व देहि दीक्षस्व तपः तप्यस्व सन्त्यज स नास्ति परिमिति एतत् कुरु बुद्धिं महामते प्रत्यक्षं यत्तदा आतिष्ठ परोक्षं पृष्ठतः कुरु सतां बुद्धिं पुरस्कृत्य सर्वलोकनिदर्शिनी राज्यं स त्वं निगृहीष्व भरतेन प्रसादितः इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 8+100तमः सर्गः सीतारामाभ्यां नमः
नवाधिकशततमः सर्गः। जाबालेस्तु वच श्रुत्वा रामः सत्यपराक्रमः उवाच परया सूक्त्या बुद्ध्या विप्रतिपन्नया भवान् मे प्रियकामार्तं वचनं यदिह उक्तवान् अकार्यं कार्यसङ्काशम् अपत्यं पत्यसन्निभं निर्मर्यादः तु पुरुषः पाप आचारसमन्वितः मानं न लभते सत्सु भिन्नचारित्रदर्शनः कुलीनम् अकुलीनं वा वीरं पुरुषमानिनं चारित्रमेव व्याख्याति शुचिं वा यदि वा अशुचिम् अनार्यस्तु आर्यसंस्थानः शौचात् हीनः तथा शुचिः लक्षण्यवत् अलक्षण्यः दुःशीलः शीलवानिव अधर्मं धर्मवेषेण यदि अहं लोकसङ्करम् अभिपत्स्ये शुभं हित्वा कियां विवर्जितां कः चेतयानः पुरुषः कार्याकार्यविचक्षणः बहुमन्येत मां लोके दुर्वृत्तं लोकदूषणं कस्य यास्यामि अहं वृत्तं केन वा स्वर्गमाप्नुयाम् अनया वर्तमानो अहं वृत्त्याहीनप्रतिज्ञया कामवृत्तो अन्वयं लोकः कृष्णः वर्तते यद्वृत्ता सन्ति राजानः तद्वृत्ता हि सन्ति प्रजाः सत्यमेव आनृशंसं च राजवृत्तं सनातनं तस्मात् सत्यात्मकं राज्यं सत्ये लोकः प्रतिष्ठितः ऋषयश्चैव देवाश्च सत्यमेव हि मेनिरे सत्यवादी हि लोके अस्मिन् परं गच्छति च अक्षयम् उद्विजन्ते यथा सर्पात् नरात् अनृत्तवादिनः धर्मः सत्यपरः लोके मूलं सर्वस्य च उच्यते सत्यमेव ईश्वरः लोके सत्ये धर्मः सदा आश्रितः सत्यमूलानि सर्वाणि सत्यात् न अस्ति परं पदं दत्तं इष्टं हुतं चैव तप्तानि च तपांसि च वेदाः सत्यप्रतिष्ठानाः तस्मात् सत्यपरो भवेत् एकः पालयते लोकम् एकः पालयते कुलं मज्जति एकः हि निरये एकः स्वर्गे महीयते सोऽहं पितुर्निदेशं तु किमर्थं न अनुपालये सत्यप्रतिश्रवः सत्यं सत्येन समयीकृतं नैव लाभात् न मोहात् वा न च अज्ञानात्तमो अन्वितः सेतुं सत्यस्य वेत्स्यामि गुरोः सत्यप्रतिश्रवः असत्यसन्धस्य सतः छलस्य अस्थिरचेतसः नैव देवा न पितरः प्रति इच्छन्ति इति नः श्रुतं प्रत्यगात्मम् इमं धर्म्यं सत्यं पश्यामि अहं ध्रुवं भारः सत्पुरुषैः चीर्णः तदर्थम् अभिनन्द्यते क्षात्रं धर्मम् अहं त्यक्ष्ये हि अधर्मं धर्मसंहितं क्षुद्रैः नृशंसैः लुब्धैश्च सेवितं पापकर्मभिः कायेन कुरुते पापं मनसा सम्प्रदार्य तत् अनृतं जिह्वया च आह त्रिविधं कर्मपातकं भूमिः कीर्तिः यशो लक्ष्मीः पुरुषं प्रार्थयन्ति हि सत्यं समनुवर्तन्ते सत्यमेव भजते ततः श्रेष्ठं हि अनार्यमेव स्यात् यद्भवान् अवधार्य माम् आह युक्तिकरैः वाक्यैः इदं भद्रं कुरुष्वः कथं हि अहं प्रतिज्ञाय वनवासम् इमं गुरोः भरतस्य करिष्यामि वचः कित्वा गुरोः वचः स्थिरा मया प्रतिज्ञाता प्रतिज्ञा गुरुसन्निधौ प्रकृष्टमानसा देवी कैकेयी च अभवत्तदा वनवासं वसन्नेव शुचिः नियतभोजनः मूलपुष्पफलैः पुण्यैः पितॄन् देवांश तर्पयन् सन्तुष्ट पञ्चवर्गो अहं लोकयात्रां प्रवाहये अकुहः श्रद्धादानः सन् अकार्यविचक्षणः कर्मभूमिम् इमां प्राप्य कर्तव्यं कर्म यत्शुभम् अग्निवायुश्च सोमश्च कर्मणां फलभागिनः शतं क्रतूनाम् आहृत्य देवराट् त्रिदिवं गतः तपांसि उग्राणि च आस्थाय दिवं प्राप्तः महर्षयः अमृष्यमाणः पुनरुग्रतेजा निशम्य तत् नास्तिकवाक्यहेतुम् अथ अब्रवीतं नृपतेः तनूजः विगर्हमाणः वचनानि तस्य सत्यं च धर्मं च पराक्रमं च भूतानुकम्पां प्रियबाधितां च द्विजातिदेव अतिथिपूजनं च पन्थानमाहुः त्रिदिवस्य सन्तः
तेन एवम् आज्ञाय यतावत् अर्थं एकोदयं सम्प्रतिपद्य विप्राः धर्मं चरन्तः सकलं यतावत् काङ्क्षन्ति लोकागमम् अप्रमत्ताः निन्दामि अहं कर्म कृतं पितुः तद् यत्त्वाम् अगृह्णात् विषमस्थबुद्धिं बुद्ध्या अनया एवं विदया चरन्तं सुनास्तिकं धर्मपथात् अपेतं यथा हि चोरः स तथा हि बुद्धः तथागतं नास्तिकम् अत्र विद्धि तस्मात् यः शक्यतमः प्रजानां स नास्तिकेन अभिमुखः बुधः स्यात् त्वत्तः जनाः पूर्वतरे द्विजाश्च शुभानि कर्माणि बहूनि चक्रुः चित्वा सदा इमं च परं च लोकं तस्मात् द्विजाः स्वस्ति कृतं हुतं च धर्मे रताः सत्पुरुषैः समेताः तेजस्विनः दानगुणप्रधानाः अहिंसकाः वीतमलाश्च लोके भवन्ति मृग्याः मुनयः प्रधानाः इति ब्रुवन्तं वचनं सरोषं रामं महात्मानम् अधीनसत्त्वम् उवाच पत्यं पुनरास्तिकं च सत्यं वचः च अनुनयं च विप्रः न नास्तिकानां वचनं ब्रवीमि अहं न नास्तिकः अहं न च नास्ति किञ्चन समीच्य कालं पुनरास्तिकः अभवं भवेयकाले पुनरेव नास्तिकः स चापि कालो अयमुपागतः शनैः यथा मया नास्तिकवागुदीरिता निवर्तनार्थं तव रामकारणात् प्रसादनार्थं च मया एतद् ईरितम् इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 9+100तमः सर्गः सीतारामाभ्यां नमः 10+100तमः सर्गः क्रुद्धमाज्ञाय रामं तो वसिष्ठः प्रत्युवाचः जाबालिः अपि जानीते लोकस्य अस्य गत आगतिं निर्वर्तयितु कामस्तु त्वाम् एतद्वाक्यमब्रवीत् इमां लोकसमुत्पत्तिं लोकनाथ निबोध मे सर्वं सलिलमेव आसीत् पृथ्वी तत्र निर्मिता ततः सम् अभवत् ब्रह्मा स्वयंभूः दैवतैः सह स वराहः ततो भूत्वा प्रउज्जहार वसुन्धरा असृजत् च जगत् सर्वं सह पुत्रैः कृतात्मभिः आकाशप्रभवः ब्रह्मा शाश्वतः नित्य अव्ययः तस्मात् मरीचिः संजज्ञे मरीचेः कश्यपस्सुतः विवस्वान् कश्यपात् जज्ञे मनुः वैवस्वतः स्वयं स तु प्रजापतिः पूर्वम् इक्ष्वाकुः तु मनोः सुतः यस्य इयं प्रथमं दत्ता समृद्धा मनुनामहि तम् इक्ष्वाकुम् अयोध्यायां राजानं विधिपूर्वकम् इक्ष्वाकोः तु सुतः श्रीमान् कुक्षिः इत्येव विश्रुतः कुक्षेः अद आत्मजः वीरः विकुक्षिः उदपद्यत विकुक्षेः तु महातेजाः बाणपुत्रः प्रतापवान् बाणस्य च महाबाहुः अनरण्यः महातपाः नानावृष्टिः बभूव अस्मिन् दुर्भिक्षः सतांवरे अनरण्ये महाराजे तस्करः वापि कश्चन अनरण्यात् महाराज पृथुराजा बभूवः तस्मात् पृथोः महातेजाः त्रिशङ्कुः उदपद्यत स सत्यवचनात् वीरः स शरीरः दिवं गतः त्रिशङ्कोः अभवत् सूनुः दुन्दुमारः महायशाः दुन्दुमारात् महातेजा यवनाश्वः व्यजायत यवनाश्वसुतः श्रीमान् मान्धाता समपद्यत मान्धातुः तु महातेजाः सुसन्धिः उदपद्यत सुसन्धेः अपि पुत्रौ द्वौ ध्रुवसन्धिः प्रसेनजित् यशस्वी ध्रुवसन्धेः तु भरतः रिपुसूदनः भरता तु महाबाहोः असितः नाम जायत यस्य एते प्रतिराजानः उदपद्यन्त शत्रवः हेहयाः ताळजङ्गाश्च शूराश्च शशबिन्दवः तांस्तु सर्वान् प्रतिव्यूह्य युद्धे राजा प्रवासितः स च शैलवरे रम्ये बभूव अभिरतः मुनिः द्वे च अस्ये भार्ये गर्भिण्यौ बभूवतुः इति श्रुतिः तत्र च एका महाभागा भार्गवं देववर्चसं भवन्दे पद्मपत्राक्षी काङ्क्षिणी पुत्रमुत्तमम् एका गर्भविनाशाय सपत्न्यै गरलं ददौ भार्गवः च्यवनः नाम हिमवन्तम् उपाश्रितः तं ऋषिं स अभ्युपागम्य काळिन्दी
तु अभ्यवादयत् स ताम् अभ्यवदत् प्रीतः वरईप्सुं पुत्रजन्मनि पुत्रः ते भविता देवी महात्मा लोकविश्रुतः धार्मिकश्च सुभीमश्च वंशकर्ता अरिसूदनः श्रुत्वा प्रदक्षिणं कृत्वा मुनिं तम् अनुमान्य च पद्मपत्रसमान अक्षं पद्मगर्भसमप्रभम् ततः सा गृहमागम्य पत्नी पुत्रमजायत सपत्न्यातो गरः तस्यै दत्तः गर्भजिगांसया गरेण सह तेन एव तस्मात् स सगरः अभवत् स राजा सगरः नाम यः समुद्रम् अखानयत् इष्ट्वा पर्वणि वेगेन त्रासयान इमा प्रजाः असमञ्जस्तो पुत्रः अभूत् सगरस्य इति नः श्रुतं जीवन्नेव स पित्रातो निरस्तः पापकर्मकृत् अंशुमानपि पुत्रः अभूत् असमञ्जस्य वीर्यवान् दिलीपः अंशुमतः पुत्रः दिलीपस्य भगीरथः भगीरथात् काकुत्स्थाः येन तु स्मृताः ककुस्तस्य तु पुत्रः अभूत् रघुः येन तु राघवाः रघोस्तु पुत्रः तेजस्वी प्रवृद्धः पुरुषादकः कल्माषपादः सौदास इत्येवं प्रतितः भुवि कल्माषपादपुत्रः अभूत् शङ्खणः तु इति नः श्रुतं यस्तु तद्वीर्यमासाद्य सह सैन्यः व्यनीनशत् शङ्कणस्य तु पुत्रः अभूत् शूरः श्रीमान् सुदर्शनः सुदर्शनस्य अग्निवर्णस्य शीघ्रगस्य मरुः पुत्रः मरोः पुत्र प्रशुश्रवः प्रशुश्रवस्य पुत्रः अभूत् अम्बरीषः महामती अम्बरीषस्य पुत्रः अभूत् नहुषः सत्यविक्रमः नहुषस्य च नाभागः पुत्रः परमधार्मिकः अजश्च सुव्रतश्चैव नाभागस्य सुतौ उभौ अजस्य च एव धर्मात्मा राजा दशरथः सुतः तस्य ज्येष्ठः असीदायादः राम इत्यभिविष्टुतः तद्गृहाण स्वकं राज्यम् अवेक्षस्व जगत् नृप इक्ष्वाकूणां हि सर्वेषां राजा भवति पूर्वजः पूर्वजेन अवरः पुत्रः ज्येष्ठः राजाभिषिच्यते स राघवाणां कुलधर्ममात्मनः सनातनं न अद्य विहन्तुम् अर्हसि प्रभूतरत्नाम् अनुषादिमेदिनी प्रभूतराष्ट्रां पितृवत् महायशः इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 10+100 सर्गः। सीतारामाभ्यां नमः।